श्री गणेशाय नमः। ॐ सं सरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। श्री कुलदेवतायै नमः। श्री कनकधारा स्तोत्रम्। अङ्गं हरे पुलकभूषणमाश्रयन्ती भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला मङ्गल्यदास्तु मम मङ्गलदेवतायाः। मुग्धा मुहुर्विदति वदने मुरारे प्रेमत्र पापप्रणिहितानि गतागतानि माल्यादृशोर्मधुकरीव महोल्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः। आमीलितार्धमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनं गतन्त्रम् आकेकरस्थितिकनिनेकपक्ष्मनेत्रं भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः। बाह्वन्तरे मधुजितश्रितकौस्तुभेया हारावलीव हरिनीलमयि विभाति कामप्रदा भगवतोऽपि कडाक्षमाला कल्याणमावतु मे कमलालयाया। कालाम्बुदा ललितोरसि कैडभारेर्धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगदा महनीयमक्षि भद्राणि मे दिशतु भार्गवनन्दनायाः। प्राप्तं पदं प्रथमतः खल्यूयल्प्रभावात् मङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापते तदेहमन्तरमेक्षणार्थं मन्दाक्षसाक्षिमकराकरकन्यकायाः। विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मधुविद्विषोऽपि ईषण्निषिदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः। इष्टाविशिष्टमदयोऽपि नराय याद्राग् दृष्टा श्रीविष्टपदं सुलभं भजन्ते दृष्टिप्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृशिष्ट मम पुष्करविष्टराया। दद्यादयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्जन विहङ्गशिशौनिषण्णे दुष्कर्मघर्ममपनीय चिराय दूरान नारायण प्रणयिनि नयनाम्बुवाः। गीर्देवतेति गरुडध्वज भामिनीति शाखम्बरीति शशिशेखरवल्लभेति सृष्टे सिदे प्रलयसिद्धेषु संस्थिताये तस्यै नमस्त्रिभुवनैकुरोस्तुरुण्ये। श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणाश्रयायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नाळेकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीडिकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु शार्ङ्गायुधवल्लभायै नमोऽस्तु देव्ये भृगुनन्दनायै नमोऽस्तु विष्णोरुरसिस्थितायै नमोऽस्तु लक्ष्म्ये कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु कान्त्ये कमलेक्षणायै नमोऽस्तु भूत्ये भुवनप्रसूत्यै नमोऽस्तु देवादिभिरर्चितायै नमोऽस्तु नन्दात्मजवल्लभायै सम्बल्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षे त्वद्वन्दनानि दुरिदाहरण्योत्यदानि मामेव मादरनिशं कलयन्तु मान्ये। सरसीजनिलय सरोजहस्ते धवलत्तमां सुगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभुदीकरि प्रसीद मह्यम्। कमले कमलाक्षवल्लभे ते करुणापुरतरङ्गितैरपाङ्गे अवलोकय माम किञ्जनानां प्रथमं पात्रमकृत्रिमं दयाया। स्तुवन्ति ये स्तुतिभिर्भूमिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमाम्। गुणाधिका गुरुधनधान्यभागिनो भवन्ति ते भवमनुभाविताशयाः। गुणाधिका गुरुधनधान्यभागिनो भवन्ति ते भवमनुभाविताशयाः।
गुणाधिका गुरुधनधान्यभागिनो भवन्ति ते भवमनुभाविताशयाः